कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवर्णिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ఇప్పుడు అభిషేక శ్లోకాలు చెప్తా. నమస్తే రుద్రమన్యవ ఉతోత ఇషవే నమః నమస్తే అస్తు ధన్వనే కరాభ్యాం తే నమో నమః యాతే రుద్ర శివా తను శాంతా తస్యైర్నమో నమః నమోస్తు నీలగ్రీవాయ సహస్రాక్షాయ తే నమః సహస్రబాహవే తుభ్యం నమోమీఢుష్టమాయ తే కపర్దినే నమస్తుభ్యం కాలరూపాయ తే నమః नमस्ते चात्तशस्त्राय नमस्ते शूलपाणये हिरण्यपाणये तुभ्यं हिरण्यपतये नमः नमस्ते वृक्षरूपाय हरिकेशाय ते नमः पशूनां पतये तुभ्यं पथीनां पतये नमः पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः आततायिस्वरूपाय वनानां पतये नमः रोहिताय स्थपतये वृक्षाणां पतये नमः नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः ओषधीनां च पतये नमः साक्षात् परात्मने उच्चैर्घोषाय देवाय पत्तीनां पतये नमः सत्त्वानां पतये तुभ्यं वनानां पतये नमः सहमानाय शान्ताय शङ्कराय नमो नमः आदीनां पतये तुभ्यं व्याधीनां पतये नमः ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निषङ्गिणे स्तेनानां पतये तुभ्यं कृत्रिमाय नमो नमः तस्कराणां नमस्तुभ्यं पतये पापहारिणे वञ्चते परिवञ्चते स्थायूनां पतये नमः नमो निचेरवे तुभ्यम् अरण्यपतये नमः उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने विस्मृताय नमस्तुभ्यम् आसीनाय नमो नमः शयनाय नमस्तुभ्यं सुषुप्ताय नमो नमः प्रबुद्धाय नमस्तुभ्यं स्थिताय परमात्मने सभारूपाय ते नित्यं सभायाः पतये नमः नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे।